ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां शाब्दभावनायाः अलौकिकत्वव्यवस्थापनविषये से ग्रन्थः दृष्टः। इदानीं ख्यानं स्वमतम् उपसंहरति अत इति मण्डनादिमतस्य अयुक्तत्वादित्यर्थः। अतः इति पूर्वोक्तानां मतानाम् अयुक्तत्वात् इत्यर्थः। स्वोक्तार्थः न्यायसुधाकृतोऽपि सम्मतः इत्याह क्लुप्तेन पदार्थेन इत्यर्थः। स्वेन उक्तः यः अर्थः इदानीं वक्ष्यमाणः यः अर्थः न्यायसुधाकृतामपि अभिप्रेतः क्लुप्तेन विनिगमनात्। क्लुप्त इति शब्दस्य पदार्थ इति ग्राह्यते। क्लुप्तः क्लुप्तेन पदार्थेन सह यदि विनिगमनाविरतः अस्ति इत्येवमर्थः ग्राह्यते। प्रकृते कृतिसाध्यत्व लिङ्क्त्वादिन इति भावः। इष्टसाधनत्व कृतिसाध्यत्वयोर्विनिगमनाविरतः मण्डनविषये पार्थसारथि मिश्रोक्त एकदेशमते अर्थभावनाभिधानानुकूला शक्तिः एवञ्च लिङ्क्त्वम् अनयोः विनिगमनाविरहः इत्येवं विनिगमनाविरहः अस्ति इति भावः। तत्र क्लुप्तेन विनिगमनाविरहः इत्यस्ति। तत्र तत्सम्बन्धित्वेन न्यायस्य आकारः कः भवेत् भवति। क्लुप्तेन इत्येव पाठः भाट्टरहस्ये दरीदृश्यते। क्लुप्तेन विनिगमनः इत्येव एकेषु पुस्तकेषु दरीदृश्यते। तस्मात् दरीदृश्यते तस्मात् क्लुप्तैर्विनिगमनाविरहः धर्मान्तरकल्पनैव उचिता उचितेत्युत्पश्यामः इत्यर्थवादाधिकरणस्थकौस्तुभे क्लुप्तैरिति बहुवचनान्तः पाठः समस्ति। तस्यापि उक्तः एव अर्थः। तत्र क्लुप्तैर्विनिगमनाविरहः धर्मान्तरकल्पनैव उचिता इत्युत्पश्यामः इति रहस्ये क्लुप्तैः इति शब्दः प्रयुक्तः। तस्य क्लुप्तैः इति शब्दस्यापि अयमेव अर्थो भविष्यति। अर्थवादाधिकरणे एवं पाठः दृश्यते। तस्याप्युक्तः एव अर्थः। क्लुप्तेन विनिगमनाविरहः तत्र क्लुप्तैः विनिगमनाविरहः इत्युक्तमस्ति। कौस्तुभे न्यायाकारः न प्रदर्शितः किन्तु तदर्थः उल्लिखितः। कौस्तुभकाराणां न्यायस्य आकारप्रदर्शने तात्पर्यं नास्ति, अपि तु न्यायेन सिद्धः अंशः यः अस्ति सः तत्र लिखितः अस्ति। न्यायसिद्धार्थः तत्र लिखितः, परन्तु न्यायस्य स्वरूपम् आकारः न लिखितः, परन्तु अत्र न्यायस्य आकारोऽपि लिखितः। क्लुप्तेन विनिगमनाविरहे कल्प्यमन्यत् सिद्ध्यति इति न्यायेन इति कारेण इदं न्यायस्य स्वरूपम् इति ज्ञायते, नाम न्यायस्य आकारः इति ज्ञायते। कौस्तुभे तावत् तत्र न्यायाकारः न प्रदर्शितः। अतः क्लुप्तैः इत्युक्तं चेदपि तत्र श्रमः नास्ति इति उल्लिखितः। अर्थवादाधिकरणे प्रभावल्याम् ईषदन्यथा अस्ति। सर्वमतेऽपि परस्परं विनिगमनाविरहस्य स्फुटत्वात् लोकेऽपि तथात्वापत्तेः। क्लुप्तेषु विनिगमनाविरहेण कल्प्यमन्यत् सिद्ध्यति इति न्यायेन अतिरिक्तः विधिशब्दनिष्ठः अलौकिकः धर्मः एव वेदे तदर्थः इति वदता शम्भुभट्टेन सप्तमी बहुवचनान्तपाठः समादृतः। तस्य कः अर्थः? क्लुप्तानां पदार्थानां मध्ये परस्परं विनिगमनाविरहे इति तदर्थः। अत्र कौस्तुभे क्लुप्तैः इत्यस्ति, प्रभावल्यां तु क्लुप्तेषु इत्यस्ति। सप्तमी दृश्यते, सप्तमी बहुवचनान्तशब्दो दृश्यते। तत्र ग्रन्थसन्दर्भः एवमस्ति। सर्वमतेऽपि परस्परं विनिगमनाविरहस्य स्फुटत्वात् लोकेऽपि तथात्वा प्रत्ययः। तत्र यत्किञ्चित् मतमानीयते चेदपि पुनः विनिगमनाविरहः दृश्यते तेषु मतेषु। अतः लोकेऽपि तथा स्यात्। लोकेऽपि इष्टसाधनत्वं वा कृतिसाध्यत्वम् इत्येवं पुनः विनिगमनं तत्र इच्छा एव विध्यर्थ इत्यादि वक्तुं न शक्यते। तत्रापि विनिगमनाविरहः भवत्येव। अतः क्लुप्तेषु विनिगमनाविरहेण कल्प्यमन्यत् सिद्ध्यति इति न्यायेन अत्र इति शब्दोऽपि अस्ति। इति शब्दः अस्ति इति कृत्वा अयं न्यायस्य आकारः इति वक्तुं शक्यते। यथा मया पूर्वमुक्तम्, अत्र इति शब्दः अस्ति इति कृत्वा अयं न्यायस्य आकारः इति। तद्वदत्रापि इति शब्दः प्रयुक्तः, परन्तु सप्तमी बहुवचनान्तपाठः अस्ति। एवं न्यायेन
अतिरिक्तः विधिशब्दनिष्ठः अलौकिकः धर्मः उक्तरीत्या अतिरिक्तः लोके क्लुप्तपदार्थापेक्षया अयम् अतिरिक्तः विधिशब्दनिष्ठः लिङ्गादिनिष्ठः अलौकिकः धर्मः एव वेदे तदर्थः लिङ्गाद्यर्थः कल्प्यते इत्येव तैः अपि उक्तं तत्र क्लुप्तेषु इत्यस्मिन् अंशे एव तात्पर्यम् अन्यः ग्रन्थभागः न विवक्षितः क्लुप्तेषु इत्यत्र तात्पर्यम् इति वदता शम्भुभट्टेन सप्तमी बहुवचनान्तपाठः समादृतः अस्ति तस्य कः अर्थः इति चेत् निर्धारणे सप्तमी स्वीक्रियते गच्छतां गच्छत्सु वा धावन् शीघ्र धावन् इत्येवं यथा निरूपणमस्ति तत्र गच्छन् गच्छत्सु इति एषः सप्तमीपि भवति यतश्च निर्धारणे इत्यनेन सप्तमी तदेव अत्र उच्यते क्लुप्तानां पदार्थानां मध्ये परस्परं विनिगमनविरहेति तदर्थः इत्येवं तत्र अनेनः अथवा अत्र सप्तमी वैशिकी सप्तमी इति वक्तुं शक्यते क्लुप्तेषु पदार्थेषु विषये यस्माद् विनिगमनविरहः अस्ति इत्येवं वा वक्तुं शक्यते भाट्टरहस्ये क्लुप्तेन इत्यस्य स्थाने क्लुप्तयोः इति पाठः स्थापितः कैश्चित् आधुनिकैर्महामीमांसकैः क्लुप्तयोः इति षष्ठी द्विवचनान्तः क्लुप्तयोः पदार्थयोर्मध्ये इत्यर्थः अस्मिन्नपि पक्षे वक्तुं शक्यते केचन आधुनिकाः महामीमांसकाः तैः भाट्टरहस्ये एव क्लुप्तेन इत्यस्मिन् स्थाने क्लुप्तयोः इति पाठः तत्र स्थापितः अस्ति क्लुप्तयोः विनिगमनम् इति अत्र क्लुप्तयोः इति प्रकृते यथावदुपपद्यते यतोहि मण्डनमिश्रमते इष्टसाधनत्वकृतिसाध्यत्वमिति द्वयमुपात्तम् पार्थसारथ्युक्त एकदेशिमते तावत् अर्थभावनाभिधानानुकूलशक्तिः संख्याभिधानानुकूलशक्तिः इत्येकः अर्थभावनाभिधानानुकूलशक्तिः लिङ्त्वमित्यपरः इत्येवं तत्र क्लुप्तयोः विनिगमनाविरहः अस्ति इत्येवम् अतः तत्र द्विवचनान्तपाठः स्थापितः अस्ति स्थापितः इत्यनेन मूले तथा नास्ति एतैः योजितम् इत्यंशः अत्र द्योत्यते सः शब्दः कथं सप्तमी वा षष्ठी वा इत्यमुचे षष्ठी द्विवचनान्तः शब्दः क्लुप्तयोः पदार्थयोर्मध्ये इत्येवं वक्तुं शक्यते आहत्य अत्र प्रकृते क्लुप्तेन इत्यस्ति कौस्तुभे क्लुप्तैः इत्यस्ति अनन्तरं प्रभावल्यां क्लुप्तेषु इति वर्तते कैश्चित् अत्र क्लुप्तयोः इत्येवम् उक्तम् सर्वस्यापि एकः एव अर्थः भविष्यति अन्ततो गत्वा इत्येवम् अभिप्रायः इदानीम् अर्थवादाधिकरणे विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः इति सिद्धान्तसूत्रव्याख्यावसरे राणके सिद्धान्तितं सप्तमं पक्षं दर्शयति अलौकिकः धर्मः इत्येवम् अत्र अलौकिकः धर्मः इति अत्र मूले अस्ति न्यायेन अलौकिकः धर्मः एव लिङ्गादिनिष्ठः इत्यस्ति तत्र अलौकिकः धर्मः इत्यस्य अयं न्यायसुधाकृतः इत्यपि अग्रे न्यायसुधाकृद्भिः अयम् अंशः क्व अङ्गीकृतः इति उक्तम् राणकः नाम न्यायसुधाकृतां विशेषतः संज्ञा अस्ति तद् ग्रन्थस्याप्यस्ति न्यायसुधायाः अपि राणक इति निरूपणं क्रियते राणके नाम न्यायसुधायाम् अर्थवादाधिकरणे एवम् अयम् अंशः सिद्धान्तितः तदेव विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः इति अर्थवादाधिकरणस्थं यत् सूत्रम् तादृशसिद्धान्तसूत्रस्य व्याख्याकाले न्यायसुधायां राणके नाम न्यायसुधायाम् अयम् अंशः सिद्धान्तितः अलौकिकः धर्मः विध्यर्थः इत्यंशः सिद्धान्तितः तं सप्तमं पक्षम् इदानीं दर्शयति अलौकिकः धर्मः इति तत्र अलौकिकः धर्मः एव लिङ्गादिनिष्ठः एव शब्दः अस्ति एव शब्देन किं व्यावर्त्यते इति चेत् न्यायसुधाकृद्भिः प्रदर्शिताः ये आदिमाः षट् पक्षाः ते अत्र निराकृताः भवन्ति अलौकिकः धर्मः इति न्यायसुधाकृत्पक्षे मते सप्तमः पक्षः अस्ति सिद्धान्तभूतः सप्तमः पक्षः अस्ति ततः पूर्वं ये षट् पक्षाः वर्तन्ते ते एव शब्देन अत्र निराकृताः भवन्ति इत्येवम् एव शब्देन प्रथमतः प्रवर्तकः लिङ्गादिः विध्यर्थः कः लिङ्गर्थः कः लिङ्गादि प्रवर्तकः लिङ्गादिरेव लिङ्गर्थः भवतु अथवा तत् क्रिया वा विलक्षणा लिङ्गः काचन विलक्षणा क्रिया एव लिङ्गर्थः भवतु अथवा अभिधा वा इदानीं पार्थसारथ्यलिखितरीत्या लिङ्गः शक्तिर्वा किं भवतु एतत् भवतु लिङ्गर्थः भवतु
आज्ञातिर्वा आज्ञारूपपदार्थः इति पूर्वं निरूपितं तादृशी आज्ञा वा लिङ्गर्थः भवतु अथवा कार्यं वा प्राभाकरमतानुरोधेन अपूर्वं कार्यविशेषः तद्वा लिङ्गर्थः भवतु इष्टहेतुता वा इष्टहेतुत्वं नाम इष्टसाधनत्वम् इष्टसाधनत्वं वा लिङ्गर्थः एवं षट् पक्षाः निरूपिताः इति एतेषां षण्णां पक्षाणां व्यावृत्तिः एव शब्देन क्रियते इत्येव पाणिन्यनुशासनम् अस्मत्पक्षेऽप्यनुकूलमेव इत्याह प्रवर्तनात्वेनेति प्रवर्तनात्वेन लिङ्वाच्यश्च कल्प्यते लिङ्गादिवाच्यश्च कल्प्यते इति प्रवर्तनात्वम् इति किमर्थम् आनीतम् पाणिन्यनुशासनविरोधो न कर्तव्यः तत्र प्रवर्तनात्वं स्वीक्रियते चेत् पाणिन्यनुशासन उपयोगोऽपि वर्तते किञ्च अत्र सुलभतया प्रतिपादनं कर्तुं शक्यते इत्येवम् न चैवं धर्मान्तरस्यापि लिङ्गादिनिष्ठत्वम् इच्छादिनिष्ठत्वं वा आदाय विनिगमनाविरहः इति वाच्यम् इदानीम् अलौकिकः धर्मः यः कल्पितः सः अलौकिकः धर्मः लिङ्शब्दे वर्तते वा इच्छायां वर्तते वा इत्यत्र पुनः विनिगमनाविरहः अस्त्येव किल यदा युष्माभिः क्लुप्तेषु विनिगमनाविरहः अस्ति क्लुप्तैः सह विनिगमनाविरहः अस्ति इत्येवम् उक्त्वा अतिरिक्तः पदार्थः कश्चन कल्पितः कल्पितस्यापि पदार्थस्य लिङ्निष्ठत्वं स्वीकर्तव्यं वा इच्छादिनिष्ठत्वं स्वीकर्तव्यं वा इत्यत्र भवतां पुनः विनिगमनाविरहः आयात्येव किल इति जिज्ञासायाम् उच्यते तत्र विनिगमकं लभ्यते इच्छादेः अस्थायित्वेन स्थायिधर्मान्तर आश्रयत्व अनुपपत्तेः भवता इच्छादिनिष्ठत्वं वा आदाय विनिगमनाविरहः इति प्रश्नः कृतः इच्छा स्वीकर्तुमेव न शक्यते कीदृशी इच्छा ग्राह्या जीवसमवेता इच्छा ग्राह्या वा अथवा तादृश उपनिषद्बोध्य पुरुषसमवेत इच्छा ग्राह्या वा जीवसमवेत इच्छा अस्थायिनी अस्ति उपनिषद्बोध्य पुरुषसमवेत इच्छा तादृशपुरुषसमवेत इच्छा अग्रे पुनः तत्र चतुर्थपक्षे व्यवस्थाप्यते एव तस्मिन् पक्षे सः पक्षः आद्रियते चेदपि तत्र पुनः अलौकिकधर्मकल्पनमेव विरुद्धं भवति इति नाम पुरुष उपनिषद्बोध्य पुरुषे विद्यमानाया इच्छा तस्याम् इच्छायाम् अयम् अलौकिकः धर्मः कल्प्यते इति यदि उच्यते तर्हि पुनः इच्छा भवता उपनिषद्बोध्य पुरुष इच्छा स्वीकृता चेत् सैव एतत् भवतु लिङ्गादि वैदिकस्थले लिङ्गादिवाच्य भवतु जीवानां च विनिगमनाविरहः तदपेक्ष उपनिषद्बोध्यः यः पुरुषः ब्रह्माख्यः तदीय इच्छा अथवा ईश्वराख्या तदीय इच्छा एव तत्र लिङ्गादिवाच्यः इति स्वीकर्तुं शक्यते लिङ्गादिवाच्या इति स्वीकर्तुं शक्यते अलौकिकधर्मकल्पनमेव अनपेक्षितं भवति किमर्थम् अलौकिकः धर्मः वेदे इच्छा न सम्भवति इति उपनिषद्बोध्यपुरुषीय इच्छा तु स्वीकर्तुं शक्यते इत्येवं तत्र चतुर्थपक्षे पुनः अनुधावनं भवति इति कृत्वा तादृश उपनिषद्बोध्यपुरुषीय इच्छा न ग्राह्य जीवानाम् इच्छा ग्राह्य सा तु अस्थायिनी अस्ति क्षणिका अस्ति नाम तृतीयक्षणे नश्यति अतः अस्थायिपदार्थस्य स्थायिधर्मान्तरं प्रत्याश्रयत्वं कल्पयितुं कथं शक्यते नैव उपपादयितुं शक्यते आश्रयः अनित्यः तद्वृत्तिधर्मस्तु नित्यः इति ईषत् क्लिष्टकरं यद्यपि घटाः अनित्याः तद्वृत्तिधर्मः घटत्वं नित्यः इति स्वीक्रियते परन्तु अत्र तथा वक्तुं न शक्यते इति एवम् अभिप्रायः अस्ति इच्छादेः अस्थायित्वेन स्थायिधर्मान्तराश्रयत्वम् अनुपपत्ते अतः लिङ्गादिनिष्ठत्वमेव लिङ्शब्दः नित्यः इति पक्षः अस्ति तस्मात् लिङ्गः स्थायित्वमस्ति तद्वृत्तिधर्मस्यापि स्थायित्वमस्ति इत्यनुपपत्तिर्नास्ति इति तज्ज्ञानम् अलौकिकधर्मज्ञानं तज्ज्ञानं च प्रवृत्तिं प्रति कारणमिति तज्ज्ञानं नाम अलौकिकधर्मज्ञानं प्रवृत्तिं प्रति कारणं कथञ्चित् युक्तम् इति व्यक्तं कौस्तुते कथञ्चित् इति किमर्थम् उच्यते अनेन अरुचिः सूच्यते अस्मिन् पक्षे तद्बीजं तु तादृशधर्मज्ञानस्य न साक्षात् प्रवृत्तिकारणत्वमिति इतः आरभ्य व्याख्याकाराः एवं चिन्तयन्ति वस्तुतः इयम् अरुचिः इति नास्ति व्याख्याकाराः एवं वदन्ति बीजं तु तादृशधर्मज्ञानस्य न साक्षात् प्रवृत्तिकारणम्
अलौकिकधर्मज्ञानस्य साक्षात् प्रवृत्तिकारणत्वमेव नास्ति। एतच्च समनन्तरमेव वस्तुतस्तु इत्यादिकल्पे व्यक्तम्। अत्र वस्तुतस्तु कल्पे अयम् अंशः व्यक्तो भवति इति। वस्तुतः अत्र वस्तुतस्तु कल्पे एव अन्ततो गत्वा लिङ्गादिवाच्यञ्च अलौकिकं धर्मं लिङ्गादिनिष्ठं लिङ्गादिवाच्यञ्च परिकल्प्य तस्य तदनुमापकत्वकल्पना तत्रापि प्रवृत्तिप्रयोजकव्यापारत्वमस्ति इत्येव व्यवस्थाप्यते। वस्तुतस्तु पक्षे अस्य अंशस्य खण्डनं न कृतम्। नाम अलौकिकधर्मः तादृशधर्मः प्रवृत्तिं प्रति कारणं न भवति चेदपि प्रयोजकं भवत्येव। अतः श्रमः नास्ति इत्यग्रे व्यवस्थाप्यते। अनेन अलौकिकधर्मकल्पनपक्षः तिरस्कृतः इति न भवति। अत्र कथञ्चिदिति इत्यनेन कथं वक्तव्यम्? एतादृश अलौकिकधर्मकल्पनापक्षः भवदुक्तपक्षया पक्षापेक्षया युज्यते, न तु अयमेव सिद्धान्तः भवितुमर्हति इत्येवं ज्ञेयम्। अन्ततो गत्वा अग्रे वस्तुतस्तु पक्षे अलौकिकधर्मः एव स्वीकृतः, तस्य प्रवृत्तिं प्रति प्रयोजकत्वम् अङ्गीकृतं। तथा सति अत्र अस्वारस्यं द्योतितं न भवति। भवता यत् अकारणत्वम् उक्तं तत् कारणत्वं न भवति भोः, तत् प्रयोजकत्वं भवति इत्येवम् उक्तं भवति। तेन अलौकिकधर्मे अस्वारस्यमस्ति वा? नास्ति एव। अलौकिकधर्मः तैः पुनः तत्र व्यवस्थाप्यते एव। अलौकिकं धर्मं लिङ्गादिनिष्ठं लिङ्गादिवाच्यञ्च परिकल्प्य पुनः क्व वस्तुतस्तु पक्षे एव अयमंशः निरूप्यते। तस्मात् एवम् अरुचिः अत्र नास्ति कथञ्चिदित्यनेन। तत्र अरुचिः कथमिति चेत् अग्रे या चतुर्थः पक्षः उच्यते, उपनिषद्बोध्यसमवेत इच्छा इत्यादि पक्षः उच्यते, तत्काले अलौकिकधर्मकल्पना एव मास्तु। उपनिषद् सः यः पुरुषः ईश्वरो वा ब्रह्म वा, सः उपनिषत्प्रमाणगम्यः एव वर्तते। तदीय इच्छापि उपनिषत्प्रमाणगम्या अस्ति। तस्याः एव इच्छायाः क्लुप्तायाः किं भवतु? प्रवर्तनात्वं भवतु इत्येवम् अङ्गीक्रियते चेत् अलौकिकधर्मकल्पनम् अनपेक्षितं भवति। क्लुप्तमेकं लब्धम्, अतः तदादायैव उपादानं कर्तुं शक्यते। लोकेऽपि इच्छा स्वरूपवैदिकस्थलेऽपि इच्छास्वरूप अनुगमः अपि अस्ति। लोके पुरुषाशयः, वेदे तावत् उपनिषद्बोध्य ईश्वराशयः इत्येवं प्रमाणगम्यमेव तत् नाम अनुगमोऽपि भवति, प्रमाणसिद्धमपि भवति, क्लुप्तः अपि भवति इत्येवम् अलौकिकधर्मकल्पनम् अनपेक्षितमिति कथञ्चिदिति अस्वारस्यमिति वक्तुं शक्यते। अस्तु, व्याख्याकारैः एवम् अस्वारस्यमुक्तम्। कौस्तुभे अर्थवादाधिकरणे कौस्तुभे अयमंशः व्यक्तः। कौस्तुभे व्यक्तमित्यस्ति अर्थवादाधिकरणे। प्रवर्तनालिङ्गर्थः तत्त्वञ्च प्रवृत्त्यनुकूलव्यापारत्वम्। अत्र च अनुकूलत्वं जनकत्वरूपं न तु प्रयोजकत्वरूपं। तच्च लोके पुरुषेच्छावृत्ति, वेदे त्वलौकिकधर्मवृत्ति तेतन्मतनिष्कर्षः। आहत्य अन्ततो गत्य किं जातं? लिङ्गर्थः प्रवर्तन, इष्टसाधनत्वं न। प्रवर्तनात्वं नाम किं? प्रवृत्त्यनुकूलव्यापारत्वम्। अनुकूलत्वञ्च किम् इति चेत् जनकत्वरूपं न तु प्रयोजकत्वरूपं। तच्च लोके पुरुषेच्छावृत्ति, इदं यत् प्रवर्तनत्वम् अस्ति, प्रवृत्त्यनुकूलव्यापारत्वम् अस्ति, तत् पुरुषेच्छायां लोके वर्तते। वैदिकस्थले इच्छा नास्ति इति कृत्वा अलौकिकधर्मे प्रवृत्त्यनुकूलव्यापारत्वं कल्प्यते। तर्हि अलौकिकः धर्मः एव प्रवर्तनः इत्यंशः द्योतितो भवति इति एवमत्र निरूपणं कृतम्। इदानीं प्रवर्तनात्वस्य विशेषतः स्वरूपमुक्त्वा शक्यतावच्छेदकत्वस्य च निर्णयः क्रियते। शक्यतावच्छेदकं किं भवितुमर्हति इत्येवम्। वस्तुतस्तु लोकेऽपि न इच्छाया स्वरूपेण प्रवृत्तिं प्रति कारणत्वं, तदभावेऽपि तद्भ्रमेण प्रवृत्त्युदयात् स्वरूपेण कारणत्वे लिङ्गुक्तिवैयर्थ्याच्च इत्येवम्। तत्र वस्तुतस्तु पक्षः किमर्थम् आरब्धः इति चेत् अत्र पूर्वं तज्ज्ञानञ्च प्रवृत्तिं प्रति कारणम् एकः यः अंशः अस्ति तत् न सम्भवति इति वक्तुम्। तादृशज्ञानं प्रवृत्तिं प्रति कारणम् इति नाम प्रवर्तनाज्ञानं प्रवृत्तिं प्रति, अलौकिकः धर्मः इति न। अलौकिकः धर्म प्रवर्तनाज्ञानं प्रवृत्तिं प्रति कारणमिति यत् पूर्वमुक्तं क्षन्तव्यं, तदंशेन इतोपि पृष्ठे तत्र प्रवर्तनात्वञ्च प्रवृत्त्यनुकूलव्यापारत्वम्
अनुकूलत्वञ्च जनकत्वं नाम प्रवृत्तिजनकव्यापारः एव प्रवर्तना इति पूर्वं निरूपितं प्रवर्तनात्वञ्च प्रवृत्त्यनुकूलव्यापारत्वम् अनुकूलत्वञ्च जनकत्वम् इति पूर्वं निरूपितं सम्यगस्ति तर्हि प्रवृत्तिं प्रति जनकीभूतः यः व्यापारः जनकीभूतव्यापारो नाम प्रवर्तना इत्येवं प्रवर्तनायाः स्वरूपसत्याः प्रवर्तनायाः प्रवृत्तिं प्रति जनकत्वं पूर्वं प्रतिपादितमस्ति इदं प्राचीनमतानुरोधेन उक्तम् तत्र पुनः प्रवर्तनात्वं किन्निष्ठं भवति इत्यत्र मण्डनं न तत्र इष्टसाधनत्वे प्रवर्तनात्वं कल्प्यते अनन्तरं पार्थसारथिमिश्रमतानुरोधेन शक्तौ प्रवर्तनात्वं कल्प्यते इत्येतादिकम् उक्त्वा तत्र मते खण्डनम् अभिधाय नाम दूषणम् अभिधाय न्यायसुधाकृन्मतं व्यवस्थापितं प्रसङ्गात् एते सर्वेपि विचाराः आगताः इदानीं पूर्वं यदुक्तं प्रवर्तनात्वं नाम प्रवृत्त्यनुकूलव्यापारत्वम् अनुकूलत्वञ्च जनकत्वमित्यंशः पूर्वमुक्तः सः नेष्यते यत् प्राचीनैः तथा निरूप्यते तत् तथा नेष्यते इति वक्तुम् इयं पङ्क्तिरस्ति वस्तुतस्तु लोकेऽपि न इच्छायाः स्वरूपेण प्रवृत्तिं प्रति कारणत्वं पूर्वम् अस्माभिः प्रवर्तनात्वं नाम प्रवृत्त्यनुकूलव्यापारत्वम् अनुकूलत्वं जनकत्वमित्युक्तं तत्र जनकत्वमिति स्वीकर्तुं न शक्यते लोकानुरोधेनापि न शक्यते इच्छायाः स्वरूपेण स्वरूपसत्कारणं प्रवृत्तिं प्रति इति लोकेऽपि वक्तुं न शक्यते वैदिकस्थलेऽपि न भवति लोकेऽपि न भवति किमर्थं तदभावेऽपि तद्भ्रमेण प्रवृत्तिर्जाता वस्तुतः आचार्यस्य प्रवर्तना नास्ति चेदपि छात्रस्य भ्रमः जातः आचार्याणाम् अस्मिन् अंशे प्रवर्तना अस्ति इति भ्रमः जातः तादृशभ्रमानुरोधेन सः किं करोति कार्यं करोति इत्येवं तत्काले तत्र प्रवृत्तिर्दृश्यते अतः तदभावेऽपि तद्भ्रमेण प्रवृत्तिर्जात् इत्येवं एवं चिन्तयितुं शक्यते आचार्यैः विशेषतः किमपि नोक्तं तत्र पुरतः गौः चरति आचार्याणां गौः पुरतः क्षेत्रे चरति आचार्याः तां गां पश्यन्तः वर्तन्ते तद् दृष्ट्वा आचार्यः गां पश्यन्तः सन्ति इति दृष्ट्वा छात्रः एवं चिन्तयति गाम् अपि गां पश्यन्तः एवञ्च छात्रस्य मुखमपि दृष्टवन्तः गां दृष्ट्वा छात्रस्य मुखं दृष्टवन्तः एतत् सर्वं दृष्ट्वा छात्रः किं चिन्तयति आचार्याणां मनसि एवमस्ति इयं क्षेत्रे विद्यमाना गौः अत्र आनेतव्या इति मनसि अस्ति तत् मां प्रति वदन्तः सन्ति नाम मां प्रेरयन्तः सन्ति इति छात्रश्चिन्तयति तत्र आचार्यैः तथा चिन्तनं न कृतं क्षेत्रे गौः चरति अत्र शिष्योऽपि पुरतः आगतः इति शिष्यमुखं दृष्टं गामपि दृष्टवन्तः इत्येवमस्ति स्थितिः तत्सर्वं गामपि पश्यन्तः आसन् मम मुखमपि दृष्टवन्तः इति कृत्वा इयं गौः आचार्याणां या गौः क्षेत्रे चरति सा गौः अत्र आनेतव्या गोष्ठे आनेतव्या इति आचार्याणां प्रवर्तना अतः सा मया आनेतव्या मया नाम छात्रेण आनेतव्या इति आचार्याणां किमस्ति इच्छा अस्ति इति सः उन्नयति वस्तुतः आचार्याणां तथा नास्ति तथापि तथा गामपि दृष्टवन्तः अस्य मुखमपि दृष्टवन्तः इति छात्रः तथा चिन्तयति वस्तुतः प्रवर्तना नास्ति आचार्यस्य तथापि प्रवर्तनायाः भ्रमः जातः शिष्यस्य आचार्याणाम् एवं प्रवर्तना अस्ति इति भ्रमः जातः तादृशभ्रमानुरोधेन सः गाम् आनेतुं गच्छति तर्हि तत्र प्रवृत्तिर्जाता प्रवर्तना नास्ति चेदपि प्रवृत्तिर्जाता तर्हि किमस्ति तत्र प्रवर्तना ज्ञानमस्ति अतः प्रवर्तनायाः स्वरूपसत्कारणत्वम् अङ्गीक्रियते चेत् यत्र प्रवर्तना भ्रमेण प्रवृत्तिर्जायते तत्र व्यभिचारो भवति तत्र वस्तुतः प्रवर्तना नास्ति अपि तु तद् ज्ञानं वर्तते इति कृत्वा तत्र व्यभिचारः भवति इति कृत्वा दोषः स्यात् अतः प्रवर्तना ज्ञानं कारणमिति वक्तव्यं तदेव अत्र उक्तं तदभावेऽपि तद्भ्रमेण प्रवृत्तिर्जात् प्रवर्तना नास्ति चेदपि प्रवर्तना भ्रमेण प्रवृत्तिर्जायते इति कृत्वा प्रवर्तनायाः कारणत्वम् इति वक्तुं स्वरूपतः कारणत्वम् इति वक्तुं न शक्यते तद् ज्ञानम् इति वक्तव्यं भवति अतः प्रवृत्त्यनुकूलव्यापारत्वम् अनुकूलत्वञ्च जनकत्वमिति गतं प्रवृत्तिजनकव्यापारः इति वक्तुं न शक्यते प्रवृत्तिज्ञान अनुकूलव्यापारः इति भवति इदानीम् अस्तु
अपरं दूषणं स्वरूपेण कारणत्वे विमुक्तिवैयर्थ्याच्च। इदं पूर्वोक्तं दूषणमिदस्ति तदभावेऽपि तद्भ्रमेण प्रवृत्त्युदयात् इति। इदं स्वरूपतः कारणत्व पक्षे नैयायिकानां मते एवमुक्तं चेत् ज्ञानं कारणमिति सिद्ध्यति, परन्तु मीमांसकानां किं भविष्यति? अपरः एकः सिद्धान्तः अस्ति, शाब्दबोधं प्रति पदार्थः कारणम् इत्येवमेकः सिद्धान्तः अस्ति। शाब्दबोधं प्रति पदार्थः कारणम्। तत्र मन्त्राधिकरणे सर्वेषां मन्त्राणां कथं प्रमाजनकत्वम् इत्येवं जिज्ञासायां पदार्थविधया प्रमाजनकत्वम् अङ्गीक्रियते। यथा तत्र अनेन मन्त्रेण इदं कर्म कर्तव्यम् इत्यत्र मन्त्रः पदार्थः अस्ति, अथवा वाचस्तोमीयवाक्ये सर्वाः ऋचः सर्वाणि यजूंष सर्वाणि सामानि वाचस्तोमे पारिप्लवं शंसति इत्यस्मिन् स्थले सर्वे मन्त्राः तत्र पदार्थाः वर्तन्ते। तेषां पदार्थानां शाब्दबोधरूपप्रमाजनकत्वमस्ति इति कृत्वा प्रामाण्यं वक्तुं शक्यते। शाब्दबोधरूपप्रमाजनकत्वरूपं प्रामाण्यमस्ति इति मन्त्राणां प्रामाण्यं तत्र व्यवस्थापितम्। अयम् एकः पक्षः अस्ति। तत्र अग्रे अस्तु वा प्रामाण्याभावेऽपि प्रयोजनवत्वमात्रम् इति अस्ति पक्षः, परन्तु इदानीम् एतत् स्वीकुर्मः। अग्रे अनुधावनं कर्तव्यमिति कृत्वा कञ्चन एकं पक्षमादाय अनुधावनं प्रदर्श्यते तावदेव। पदार्थस्य प्रामाण्यं तत्र व्यवस्थापितमस्ति। तर्हि पदार्थः प्रमाणीभूतः इति यदि पक्षः आनीयते तत् इदानीं मया एवमुच्यते, रावणः रामेण हतः इति मया उक्तं। रावणः रामेण हतः इति तत्र पदार्थः रावणः पदार्थः, रामः पदार्थः, हननं पदार्थः इत्येवं पदार्थत्रयमस्ति। इति सर्वेपि पदार्थाः प्रकृते न वर्तन्ते। रावणस्यापि इदानीम् अस्तित्वं नास्ति, रामस्यापि यदा अहं वाक्योच्चारणं कृतवान् तत्काले अस्तित्वं नास्ति। हननं यद् रावणस्य हननं तदपि इदानीं नष्टमेव अस्ति, क्रिया पञ्चमे क्षणे नश्यति। तर्हि पदार्थः नास्ति एव, शाब्दबोधो भवति। तर्हि तत्र मीमांसकेन किं वक्तव्यं? पदार्थस्य कारणत्वं शाब्दबोधं प्रति कारणत्वम् इति वदता मीमांसकेन अत्र कथं निरूपणीयम् इति चेत्, पदार्थः स्वविषयकज्ञानद्वारा किं भविष्यति? शाब्दबोधं प्रति कारणं भवति। रामः अस्ति चेदेव तद्विषयकज्ञानं भवति इति कृत्वा ज्ञानं व्यापारः, पदार्थः शाब्दबोधं प्रति कारणमिति मीमांसकेन अङ्गीकार्यम्। यदि मन्त्रस्य शाब्दबोधं प्रति पदार्थविधया प्रामाण्यम् अङ्गीक्रियते तर्हि पदार्थः अपि प्रमाणमिति जातं। पदार्थस्य प्रमाकरणत्वम् आगतं, कारणत्वम् आगतं। पदार्थस्य कारणत्वं स्वीक्रियते चेत् मन्त्रस्थले भवतु तत्र मन्त्रः नित्यः अस्ति, शब्दः नित्यः अस्ति, परन्तु रावणः रामेण हतः इत्यस्मिन् स्थले सर्वे पदार्थाः नष्टाः वर्तन्ते। इदानीं वर्तमानकाले न वर्तन्ते। वर्तमानकाले अविद्यमानानां पदार्थानां कथं शाब्दबोधजनकत्वं स्यात् इति चेत् तद्विषयकज्ञानजननद्वारा इति वक्तव्यम्। अत्र इदानीं प्रवर्तना नास्ति चेदपि तदीय ज्ञानं तु भवति। ज्ञानं प्रति विषयस्य कारणत्वमस्ति, तद्वारा स्वविषयकज्ञानजननद्वारा सः पदार्थः शाब्दबोधं प्रति कारणमिति वक्तुं शक्यते न वा? तद्वदत्रापि वस्तुतः प्रवर्तना नास्ति, अङ्गीक्रियते। आचार्यस्य आत्मनि प्रवर्तना नास्ति, भवतु, तथापि तदीय ज्ञानं तु भवति, भ्रमस्तु जायते। तादृशभ्रमं प्रति प्रवर्तना विषयविधया कारणं भवति। भ्रमं प्रति प्रवर्तना विषयविधया कारणमस्ति। प्रवर्तनायाः भ्रमः अस्ति किल, तस्मात् भ्रमं प्रति विषयः प्रवर्तन, तादृशप्रवर्तन भ्रमं प्रति कारणं, भ्रमः प्रवृत्तिं प्रति कारणम्। आहत्य भ्रमं द्वारीकृत्य अविद्यमानापि प्रवर्तन, प्रकृते आचार्य आत्मनि अविद्यमानापि प्रवर्तना स्वविषयकज्ञानजननद्वारा प्रवृत्तिं प्रति कारणमिति वक्तुं शक्यते। तर्हि इदानीं स्वरूपेण प्रवृत्तिं प्रति कारणत्वम् इति उपपादयितुं शक्यते किल। अतः तदभावेऽपि तद्भ्रमेण प्रवृत्त्युदयात् इत्यनेन स्वरूपेण कारणत्ववारणं कथं कृतं भवति? भवदीयः एव सिद्धान्तः पदार्थः शाब्दबोधजनकः इति पक्षः कदाचित् एवं मनसि आगच्छेत्। एतदुपपादनं कथं स्यात्? इदं दूषणं न घटते किल, अन्यत्र तथा स्वीकृतं किल इति। तत्र वस्तुतः एतत् अयं पक्षः न युज्यते।
तत्र प्रत्यक्षं प्रत्येव विषयस्य कारणत्वं, तदपि लौकिकप्रत्यक्षं प्रत्येव विषयस्य कारणत्वमिति। अन्यत्र तथा न स्वीक्रियते चेदपि अयं पक्षः उद्धृतः, क्वचित् पदार्थस्य शाब्दबोधं प्रति कारणत्वम् इति पक्षः उद्धृतः, तं पक्षमाश्रित्य पुनः अत्र जिज्ञासास्य स्वरूपेण प्रवृत्तिं प्रति कारणत्वं वक्तुं शक्यते। पदार्थः नास्ति चेदपि पदार्थः स्वविषयकज्ञानं जनयति, विद्यमानः पदार्थः विषयविधया स्वविषयकज्ञानं जनयति, तादृश तज्ज्ञानम् अग्रे प्रवृत्तिं जनयति इति कृत्वा शाब्दबोधं प्रति कारणत्वं वक्तुं शक्यते। अन्यथा पदार्थस्य शाब्दबोधं प्रति कारणमिति यः पक्षः सः निरालम्बनः स्यात् इत्येवम्। अतः एवमेव अत्र अङ्गीकार्यम्, अविद्यमानस्यापि पदार्थस्य विषयविधया ज्ञानं प्रति कारणत्वम् अङ्गीकर्तुं शक्यते इत्येवम्। इति एवमुक्त्वा, नाम अविद्यमानोऽपि इदानीम् न विद्यते चेत् तस्य कारणत्वं कथमिति चेत् तदीय संस्कारः अस्ति, तादृशसंस्कारः पूर्वं केनचित् ज्ञानेन जातः अस्ति, तज्ज्ञानं प्रति तस्य कारणत्वम् अस्ति इति कथञ्चित् तद् उन्नेतुं शक्यते एव, परन्तु ज्ञानं द्वारीकृत्य कारणत्वम् अङ्गीक्रियते एव मीमांसकैः। तर्हि तं पक्षमाश्रित्य अत्र कथं दूषणं घटते इति यदि शङ्का स्यात्, प्रथमं दूषणं तथा न घटते इति भाति, अतः द्वितीयमुक्तं स्वरूपेण कारणत्वे लिङ्क्तिवैयर्थ्याच्च। यदि युष्माभिः प्रवर्तना स्वरूपसत् कारणमिति स्वीक्रियते प्रवृत्तिं प्रति, तर्हि अपरमपि दूषणमुच्यते। पूर्वोक्तदूषणं नास्ति चेत् अपरं दूषणं मया वक्तुं शक्यते, लिङ्क्तिवैयर्थ्यात्। भवता लिङ् शब्देन प्रवर्तनायाः ज्ञानं प्रवर्तना उपस्थाप्यते, लिङ् शब्दः प्रवर्तनाम् उपस्थापयति इति भवद्भिरुच्यते। प्रवर्तना यदि स्वरूपसत्कारणं तर्हि तदीय ज्ञानं किमर्थं, लिङ् उक्तिः किमर्थः अपेक्षते, लिङ्गुक्तिः किमर्थात् इत्येवं श्रमः स्यात्। यतोहि स्वरूपसत्कारणमिति यः पद इति यदि आनीयते तर्हि तस्य शाब्दबोधे भानं नापेक्षते, तद् वस्तुतन्त्रे अस्ति चेदेव अलम्। वह्निः दहति इति ज्ञानम् अस्ति चेत्, अथवा अयं वह्निः इति ज्ञानम् अस्ति चेत् वह्निर्दहति इति न, स्पर्शः जातश्चेत् दहति, ज्ञानं भवतु मा वा भवतु, अत्र वह्निरस्ति अयं वह्निः इति ज्ञानं नास्ति चेदपि स्पर्शे जाते दाहः भवत्येव इति स्वरूपसत्कारणस्य प्रमेयमस्ति। प्रकृते इदानीं लिङ्गुक्तिः किमर्थं गाम् आनय इत्याचार्येण लिङ् शब्दप्रयोगः किमर्थं क्रियते इति चेत्, शिष्यस्य मदीया प्रवर्तना ज्ञाता भवतु इत्येतदर्थं क्रियते। सः यदि शब्दोच्चारणं न करोति, गाम् आनय, गाम् आनयति इत्युक्तं चेदपि नालं, कः गाम् आनयति इत्येवं किञ्चित् तस्य प्रवृत्तिर्न भवति शिष्यस्य। कदा शिष्यस्य प्रवृत्तिर्भवति, गामानय इति लिङ् लोट्वा प्रयुज्यते चेदेव प्रवृत्तिर्भवति। अतः तत्र लिङ् शब्दम् उच्चार्य आचार्यः किं कर्तुमिच्छति, स्वस्यां प्रवर्तनां ज्ञापयितुमिच्छति परस्य शिष्यस्य। यदि प्रवर्तना स्वरूपसत्कारणं स्यात्, लिङ्गुक्तिः व्यर्था आपद्येत। तेन मम प्रवर्तना ज्ञाता भवतु, शिष्येण मदीया प्रवर्तना ज्ञाता भवतु इत्येतदर्थं लिङ् प्रयोगः क्रियते। भवता तु प्रवर्तना स्वरूपसत्कारणमुच्यते चेत् लिङ् नाम प्रवर्तना ज्ञानसम्पादनार्थं यद् लिङ् प्रयुज्यते तद् व्यर्थमापद्येते, प्रवर्तना ज्ञानमेव नापेक्षते किल। इदानीं भवता स्वरूपसत्कारणमित्युच्यते, ज्ञानं किमर्थं, ज्ञानस्य अपेक्षा एव नास्ति, वस्तुतः तदस्ति चेदलम् इत्येवम्। अतः तादृशज्ञानसम्पादनार्थं यः यत्नः सः अनपेक्षः स्यात् इत्येवम्। अतः स्वरूपेण कारणत्वे अङ्गीक्रियमाणे लिङ्गुक्तिवैयर्थ्याच्च। अतः किम् अङ्गीकार्यं, प्रवर्तनात् ज्ञानं कारणमिति पर्यन्तं गन्तव्यमेव। प्रवर्तना कारणमिति न भवति, भ्रमेणापि प्रवृत्तिर्जायते। किञ्च दूषणान्तरमप्युक्तं, तादृशप्रवर्तना ज्ञानसम्पादनं ज्ञानं भवतु इत्येतदर्थं लिङ् शब्दप्रयोगः यः क्रियते सोऽपि व्यर्थः आपद्येत इत्येतादृशदोषस्य सद्भावात् तत्र ज्ञानं कारणमिति वक्तव्यं। नाम तत् ज्ञायमानं सत्कारणं, न तु विद्यमानं सत्कारणम्। अस्तु, तथैव स्वीकुर्मः। यथा अत्र पूर्वमुक्तं राणकेव उक्तमस्ति, तज्ज्ञानञ्च प्रवृत्तिं प्रति कारणमित्युक्तं, तथा वा भवतु इति चेत् तदपि न, नापि तज्ज्ञानस्य कारणत्वं। स्वरूपतः कारणत्वम् इति पक्षः गतः, ज्ञानपर्यन्तम् अनुधावनं कृतम्। अस्तु, प्रवर्तना ज्ञानं प्रवृत्तिं प्रति कारणमिति चेत् तदपि न। किमर्थं, तज्ज्ञानस्यापि प्रवृत्तिं प्रति कारणत्वं नेष्यते। किमर्थम्, इष्टसाधनत्वात् यनुमापकतया प्रवृत्तिविशेषं प्रति
प्रयोजकतया एव अन्वयव्यतिरेकसिद्धौ कारणत्वकल्पने गौरवात् मानाभावात् पाठभेदः अस्ति। इष्टसाधनत्वाद्यनुमापकतया पूर्वं यः सम्बन्धः उक्तः स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयोज्यत्वमिति सम्बन्धः उक्तः। तादृशसम्बन्धव्याख्यानकाले इदम् उक्तमस्ति। प्रवर्तना घटितः हेतुर्भवति। तादृशप्रवर्तना घटितहेतुविषयकज्ञानविशेषः भवति व्याप्तिज्ञानं। व्याप्तौ अपि हेतुः घटकत्वेन अस्ति इति कृत्वा तादृशव्याप्तिज्ञानेन अनुमितिः इष्टसाधनत्वाद्यनुमितिः तत्प्रयोज्यत्वं प्रवृत्तौ अस्ति इत्येवम्। तर्हि प्रवृत्ति तादृशप्रवर्तनाज्ञानसद्भावे इष्टसाधनताज्ञानसद्भावः, तत्सद्भावे प्रवृत्तिः, प्रवर्तनाज्ञानाभावे इष्टसाधनत्वाद्यनुमित्यभावः, तदभावे प्रवृत्त्यभावः इत्येवम् इष्टसाधनत्वादि अनुमितिं द्वारीकृत्यैव प्रवृत्तिविशेषं प्रति प्रवर्तनाज्ञानस्य अन्वयव्यतिरेकौ सिद्धौ। तेन प्रयोजकत्वमेव आयाति। जनक प्रयोजकमिति सामान्यतः उच्यते इति कृत्वा तत्र प्रवर्तनाज्ञानस्य इष्टसाधनताद्यनुमितिं प्रत्येव कारणत्वमस्ति, प्रवृत्तिं प्रति कारणत्वं नास्ति। प्रवृत्तिं प्रति तु इष्टसाधनत्वाद्यनुमितिः कारणम् इत्येवम् इष्टसाधनत्वाद् अनुमितिः न इष्टसाधनता ज्ञानं, प्रवृत्तिविशेषं प्रति इष्टसाधनता ज्ञानं कारणम्, इष्टसाधनता ज्ञानम् अनुभव स्मृत्यादि साधारणं। यदा स्मृतिर्भविष्यति ततः पूर्वं पुनः अनुमितिपर्यन्तं गन्तव्यम्, अनुभवपर्यन्तं गन्तव्यम्। तर्हि इष्टसाधनत्वाद्यनुमितिः यदा वाक्यं पठ्यते तत्काले भवति। प्रवृत्तिस्तु सायङ्काले सन्ध्यावन्दने भवति। प्रातःकाले अहरः सन्ध्यामुपासीति इति वाक्यं पठितम्, अथवा अस्तु अग्निहोत्रं जुहोति इति ब्रह्मचर्यावस्थायामेव अग्निहोत्रं जुहोति इति वाक्यं पठितं तत्काले एव विशेषतः मीमांसाध्ययनकाले एव इष्टसाधनत्वाद्यनुमितिर्जाता। प्रवृत्तिस्तु विवाहोत्तरकाले तत्र आधानाद्युत्तरकाले प्रवृत्तिर्भवति। तत् इष्टसाधनत्वाद्यनुमितिः तत्काले नास्ति। इष्टसाधनत्वाद्यनुमितिः ब्रह्मचर्यावस्थायामेव यदा वेद अध्ययनपूर्वकतया शास्त्राध्ययनं क्रियते तत्रैव इष्टसाधनत्वाद्यनुमितिर्जाता अस्ति। अतः इष्टसाधनत्वाद्यनुमितिः अपि प्रवृत्तिं प्रति कारणमिति सार्वत्रिकं नास्ति। तादृश इष्टसाधनत्वं यत् पूर्वम् अनुमितं तत् स्मर्यते तथा अनुष्ठानकाले इति स्मरणं प्रवृत्तिं प्रति कारणं। तर्हि प्रवृत्तिं प्रति इष्टसाधनता ज्ञानं कारणम् अनुभवस्मृत्यादि साधारण्येन। यदि स्मृति स्वीक्रियते पुनः इतोपि पृष्ठे अनुभवपर्यन्तं गन्तव्यम्। इष्टसाधनत्व अनुमितिः, तादृश इष्टसाधनत्वानुमितिः प्रवर्तनाज्ञानेन भवति इति कृत्वा प्रवर्तनाज्ञानं प्रवृत्तिं प्रति प्रयोजकं भवति, कारणं न भवति। अतः इष्टसाधनत्वाद्यनुमापकतया प्रवृत्तिविशेषं प्रति, अत्रापि विशेषशब्दः किमर्थः इति चेत् काचित् प्रवृत्तिः स्वेच्छाधीना भवति, काचित् प्रवृत्तिः परेच्छाधीना भवति। यत्र स्वेच्छाधीना प्रवृत्तिरस्ति तत्र प्रवर्तनाज्ञानस्य प्रयोजकत्वमपि नास्ति। यथा स्वयमेव अन्वयव्यतिरेकाभ्याम् इष्टसाधनत्वम् अनुमाय प्रवर्तते। भोजनं क्रियते चेत् बुभुक्षायाः वारणं भवति, न क्रियते चेत् बुभुक्षायाः वारणं न भवति। अन्वयव्यतिरेकाभ्यां भोजनस्य विजातीयतृप्तिजनकत्वं सिद्धम्। तर्हि स्वयमेव इदानीम् इष्टसाधनत्वादिकम् अनुमाय भोजने प्रवर्तते। बुभुक्षावारणार्थं विजातीयतृप्तिसिद्ध्यर्थं वा भोजने प्रवर्तते। अत्र प्रवर्तनाज्ञानमेव नास्ति, स्वेच्छाधीना प्रवृत्तिरस्ति। अतः तादृशप्रवृत्तिं प्रति प्रवर्तनाज्ञानस्य प्रयोजकत्वमपि नास्ति। तस्मात् प्रवृत्तिविशेषं प्रति प्रयोजकतयैव अन्वयव्यतिरेकसिद्धौ कारणत्वकल्पने गौरवः। अतः कारणत्वं कल्पयितुं न शक्यते। गौरवं नाम कः अभिप्रायः इति चेत् यदि पुनः कारणत्वं कल्प्येत तर्हि तत्र अनुमितेः व्यापारत्वम् अङ्गीकार्यम्, इष्टसाधनताज्ञानस्य व्यापारत्वम् अङ्गीकार्यम्। तर्हि व्यापारत्वपक्षः आगतश्चेत् कार्यकारणभावत्रयं भवति। कारणजन्यत्वं, कार्यजनकत्वं, पुनः करणस्य तज्जनकत्वम् इत्यादि कार्यकारणभावत्रयं कल्पनीयं भवति इति कृत्वा गौरवम्। प्रयोजकत्वम् अङ्गीक्रियते चेत् कार्यकारणभावद्वयमेव भवति। प्रवर्तनाज्ञानस्य इष्टसाधनत्वानुमितिं प्रति कारणत्वम्, इष्टसाधनतानुमितेः नाम अनुमितिः नाम ज्ञानस्य प्रवृत्तिं प्रति कारणत्वमिति कार्यकारणभावद्वयमेव। व्यापारत्वकल्पने त्रयं स्यात्। मध्ये व्यापारः नाम अस्य प्रयोजकस्थाने यः वर्तते प्रवर्तन ज्ञानं यद्वर्तते तस्य पुनः प्रवृत्तिं प्रत्यपि कारणत्वं कल्पनीयमिति कृत्वा कार्यकारणभावत्रयम् आपद्यते।
अतः तदपेक्षया प्रयोजकत्वाङ्गीकारे कार्यकारणभावद्वयेव पर्यवस्यति इति कृत्वा लाघवमस्ति। अतः कारणत्वकल्पने गौरवं किञ्च मानाभावादिति पाठान्तरम् इदमपि युज्यते। तत्र साक्षात् अन्वयव्यतिरेकसम्बन्धः यत्र अस्ति तत्र कारणत्वं कल्प्यते। प्रकृते च इतराधीनतयैव अन्वयव्यतिरेकः वर्तते इति कृत्वा प्रयोजकत्वमेव वक्तव्यं, कारणत्वं वक्तुं न शक्यते। यथा इदानीं दण्डस्य घटं प्रति सामान्यतः नैयायिकैः कारणत्वम् उच्यते चेदपि साक्षात् घटं प्रति कारणत्वं वक्तुं न शक्यते। दण्डेन चक्रभ्रमणं, चक्रभ्रमणे सति घटोत्पत्तिः, दण्डेन चक्रभ्रमणं यदि न कृतं तर्हि घटोत्पत्तिर्न भवति। इत्येवं चक्रभ्रमणं द्वारीकृत्य एव वक्तव्यं, साक्षात् अन्वयव्यतिरेको न स्तः। तादृश साक्षात् अन्वयव्यतिरेकाभावे प्रयोजकत्वकल्पनमेव वरम् इत्येवम्। यथा इदानीं एतद् अन्यस्मिन्नपि स्थले किमुच्यते, कुलालपितुः अपि जननद्वारा घट सम्बन्धः, कुलालजननं यदि नास्ति तर्हि अग्रे कालान्तरे घटोत्पत्तिर्न भवति। इत्येवं घटेन पितुः यः सम्बन्धः नाम अन्वयव्यतिरेकौ यौ स्तः, सः कुलालं द्वारीकृत्य पुत्रं द्वारीकृत्य वक्तव्यं भवति। वक्तुं शक्यते परन्तु पुत्रं द्वारीकृत्य वक्तव्यं, साक्षात् अन्वयव्यतिरेको न स्तः। यत्र साक्षात् अन्वयव्यतिरेको भवतः तत्रैव कारणत्वं कल्प्यते। यागस्वर्गयोः साक्षात् अन्वयव्यतिरेको शाब्दबोधात् अवधारितौ। तादृशशाब्दबोधेनैव कारणत्वम् अवधारितम्, अन्वयव्यतिरेको अवधारितौ इति मास्तु, कारणत्वम् अवधारितम्। अनुभवस्य स्मृतिं प्रति साक्षात् अन्वयव्यतिरेकौ सिद्धौ। अतः तत्र व्यापारं द्वारीकृत्य अन्वयव्यतिरेको इति न, व्यापारः संस्कारः कालान्तरे कल्प्यते। साक्षात् अनुभवसत्त्वे तद्विषयकस्मरणसत्त्वम्, अनुभवाभावे तद्विषयकस्मरणाभावः इति। व्यापारं संस्कारमद्वारीकृत्यैव अन्वयव्यतिरेकौ तत्र सिद्धौ वर्तेते इति कृत्वा कारणत्वं कल्प्यते। तद्वदत्र नास्ति इति। अतः तादृश साक्षात् अन्वयव्यतिरेकसम्बन्धः यत्र वर्तते तत्र कारणत्वं कल्पयितुं शक्यते। इदमेव तत्र मानं भवति। प्रकृते तथा च नास्ति इति कृत्वा मानाभावादित्यपि अत्र वक्तुं शक्यते। इत्येवं रीत्या पूर्वं यद् निरूपितं प्रयोजकत्वं जनकत्वमिति तदत्र न ग्राह्यं। जनकत्वमिति वक्तुं न शक्यते, यतोहि स्वरूपतः तस्य कारणत्वं नास्ति इत्यत्र दूषणद्वयमुक्तम्। अतः तज्ज्ञानं कारणमिति वक्तव्यं भवति राणकोक्तरीत्या। तज्ज्ञानमपि कारणम् इति वक्तुं न शक्यते, तज्ज्ञानं प्रयोजकमित्येव वक्तव्यं भवति। इत्येवं तर्हि प्रवर्तनात्व स्वरूपं परिष्कर्तव्यं भवति, पूर्वोक्तस्वरूपं नालम् इत्येवम् अत्र अभिप्रायः द्योतितः। नमस्कारः।